फलाध्यायस्य प्रथमपादस्य आवर्तिपादस्य दशमम् अधिकरणम् अग्निहोत्राद्यधिकरणम्। अग्निहोत्रादितु तत्कार्यायैव तत्सम्भवात् अतोऽन्यापि ह्येकेषामुभयोः यदेव विद्ययेति हि इति सूत्रत्रयात्मकम् इदम् अधिकरणम्। तस्य पारायणम् इतरस्याप्येवमसंश्लेषः इति विद्याबलात् सुकृतस्याप्यसंश्लेषः उक्तः। अग्निहोत्रादीनां नित्यनैमित्तिकानां स्वाश्रमधर्माणामपि सुकृतत्वसामान्येन तत्फलस्य अश्लेषात् अनिच्छतः अननुष्ठाने प्राप्ते उच्यते अग्निहोत्रादितु इति। तुशब्दः सुकृतान्तरेभ्यो विशेषणार्थः। अग्निहोत्राद्याश्रमधर्मः फलाश्लेष असम्भवात् अनुष्ठेया एव। तदसम्भवश्च तत्कार्यार्थत्वात् तेषां विद्याख्यकार्यायैव हि विदुषः अग्निहोत्राद्यनुष्ठानम्। कथमिदमवगम्यते तद्दर्शनात् दृश्यते हि तमेतं वेदानुवचनेन ब्राह्मणा विविदिषन्ति यज्ञेन दानेन तपसा नाशकेनेत्यादिना अग्निहोत्रादीनां विद्याफलसाधनत्वम्। विद्यायाश्च आप्रयाणात् अभ्यासाधेयातिशयायाः हरहरुत्पद्या उत्पाद्यत्वात् तदुत्पत्त्यर्थम् आश्रमकर्मापि अहरहरनुष्ठेयमेव। अन्यथा आश्रमकर्मलोपे दूषितान्तःकरणस्य विद्योत्पत्तिरेव न स्यात्। यद्यग्निहोत्रादिसाधुकृत्याः विद्योत्पत्त्यर्थाः विद्योत्पत्तेः प्राचीनं च सुकृतं यावत् सम्पातमुषित्वा प्राप्यान्तं कर्मणस्तस्य इति अनुभवेन विनष्टं भुक्तशिष्टं च प्रारब्धफलं सुहृदस्साधुकृत्याम् इत्यस्य को विषयः तत्राह अतोऽन्यापि ह्येकेषामुभयोः अतः अग्निहोत्रादिसाधुकृत्यायाः विद्योत्पत्त्यर्थायाः अन्यापि विद्यादिगमात् पूर्वोत्तरयोरुभयोरपि पुण्यकर्मणोः प्रबलकर्मप्रतिबद्धसाधुकृत्याः अनन्ताः सम्भवन्त्येव। तद्विषयमिदम् एकेषां शाखिनां वचनम्। तस्य पुरादायमुपयान्ति सुकृतः साधुकृत्याम् इति विद्यया अष्टविनाशश्रुतिभ्यश्च श्रूयते तद्विषया। यदेव विद्ययेति यदेव अनुष्ठितस्यापि कर्मणः फलप्रतिबन्धसम्भवं पूर्वोक्तं स्मारयति। न विद्यया तदेव खलु यदेव विद्यया श्लेषविनाशश्रुतिश्च तद्विषया। अनुष्ठितस्यापि कर्मणः फलप्रतिबन्धसम्भवं पूर्वोक्तं स्मारयति। यदेव विद्ययेति हि यदेव विद्यया करोति तदेव वीर्यवत्तरम् इति उद्गीतविद्यायाः क्रतुफलाभिसम्बन्धफलत्वावधानेन अनुष्ठितस्यापि कर्मणः फलसम्बन्धसूच्यते। अतः विदुषोऽनुष्ठितप्रतिबद्धफलविषयं सुहृदः साधुकृत्यामिति शाठ्यायनिकम् इति अग्निहोत्राद्यधिकरणम्।
श्रीमते रामानुजाय नमः। इतः प्राक्तनम् अधिकरणम् इतरस्याप्येवमशमश्लेषः पाते तु अनारब्धकार्ये एव तु पूर्वे तदवधेः। अत्र पूर्वतन अधिकरणद्वये इतरस्याप्येवमसंश्लेषः उक्तः। पुण्यस्यापि संश्लेषो नास्ति, पुण्यस्यापि पाप्मशब्दवाच्यत्वात्। ब्रह्मवित् अतः पुण्यमपि संश्लिष्टं न भवति, पापं तु सर्वथा न। तत् विद्याबलात् भवति। विद्यायाः माहात्म्यात् ब्रह्मविद्यायाः सम्बन्धात् भवति। विद्याबलात् सुकृतस्यापि असंश्लेषः, दुष्कृतस्य तु असंश्लेषः पूर्वमेव प्रोक्तः। तर्हि सुकृतम् इत्येवं रूपेण स्वीकृत्य सुकृतस्य संश्लेषो नास्ति चेत् अग्निहोत्रादिकं किमर्थं कर्तव्यम्? अग्निहोत्रादि इत्युक्तत्वात् अग्निहोत्रं, दर्शपूर्णमासः, नित्य उपासनं, नित्यं संध्यावन्दनं, सर्वं नित्यनैमित्तिकप्रायश्चित्तादि कार्यम् इत्यर्थः। अतः अग्निहोत्रः नित्यकार्यरूपेण समायाति। दर्शपूर्णमासः, दर्शेष्टिः पौर्णमासेष्टिः प्रति दर्शे अमावास्यायां प्रति पौर्णमास्यायां च कर्तव्यम्। नैमित्तिकं कर्म निमित्तम् आयाति। दर्शं निमित्तम्, अथवा दर्श आधारेण प्रति दर्शं नित्यमेव कर्तव्यम् इत्यपि वक्तुं शक्यते। इदानीम् एतत् सर्वं तु अग्निहोत्रादिकम् आश्रमधर्म। यदा गृहस्थः तदानीं तदाश्रमे विद्यमानः अग्निहोत्रादिकम् अनुतिष्ठेत्। ब्रह्मचर्याश्रमे यदा आसीत् तदानीम् औपासनस्थाने समिदाधानम् अनुतिष्ठेत्। एवं नित्यनैमित्तिकादिकं निखिलमपि आश्रमधर्मादिकं यद् अनुतिष्ठति तेन पुण्यमेव खलु जायते। अतः सुकृतम् उपजायते। अतः सुकृतम् इदं सर्वं सुष्ठु फल अवापकम् इत्यर्थः। तर्हि अग्निहोत्रादिना अनुष्ठितेन प्राप्यमाणं यत् पुण्यमस्ति, धर्मः अस्ति, सुकृतं वर्तते, तस्य फलं तु भवेदेव। तर्हि फलं भवति चेत् पुनः अत्र बन्धितः एव भवति। अतः एतस्य अनुष्ठानमेव नापेक्षितम्। यदि अनुष्ठानमेव नापेक्षितं तर्हि कुर्वन्त्येव न, तदानीम् अस्मिन् सूत्रे इदम् अनुष्ठेयमेव इति वक्तुं सिद्धान्तं प्रतिपादयितुम् इदम् आरब्धम्। अतः वक्ति स्वाश्रमधर्माणामपि सुकृतत्वसामान्येन तत्फलस्य अश्लेषात्। तदपि सुकृतमेव, अतः तत्फलं तु श्लिष्टं न भवति। यतः ब्रह्मविद् तत् कुर्यात् उत न।
केचन वयं तु ब्रह्मविदः वयम् इति मत्वा न कुर्मः। हमें क्यों चाहिए ये सब कर्म, हमारे लिए जरूरत नहीं है, क्योंकि हम मुमुक्षु हो गए, शरणागत हो गए, पर भगवान का अनुसंधान सतत कर रहे हैं, इसलिए नहीं जरूर है। यदि इच्छति तर्हि कर्तुं शक्यते, यदि नेच्छति तर्हि नापि कुर्यात्। तर्हि अनुष्ठान अननुष्ठानयोः उभयोः अपि समानमेव फलम्। अतः सर्वेपि अनुष्ठानं न कुर्युः। एवं अननुष्ठाने प्राप्ते, अनिच्छतः अननुष्ठाने प्राप्ते उच्यते अननुष्ठानं न संभवति, अनुष्ठेयमेव कार्याय एव। यथा सुकृतान्तरं वर्तते तस्य कदाचित् नास्ति न स्यात् अनुष्ठानं, परन्तु एतत्तु नित्यनैमित्तिकादिकं तत्तु अनुष्ठेयमेव। स्पष्टयति सुकृतान्तरेभ्यो भिन्नरूपेण विद्यमानम् इदम् अग्निहोत्रादिकं नित्यकर्मादिकं कदाचित् फलान्तरदृष्ट्या क्रियमाणं नानुतिष्ठति चेदपि चलति, परन्तु नित्यं कर्म नैमित्तिकं कर्म इत्येवं रूपेण यद्वर्तते तत् कथमपि दूरीकर्तुं नार्हति। अतः स्पष्टयति अग्निहोत्राद्याश्रमधर्माः फलाश्लेषसम्भवात् फल अश्लेष असंभवात् फलं तु संश्लिष्यते एव। अग्निहोत्रं करोति चेत् फल अश्लेष असंभवात् नाम फलश्लेष संभवात् इत्यर्थः। ते च धर्माः अनुष्ठेया एव। फल अश्लेष असंभवः कथम् इति चेत् तत्कार्यार्थत्वात्, तत्कार्यं तत्फलम् अवापयति। किं कार्यं? फल अश्लेष असंभवः फलम् उत्पादयत्येव, परन्तु किं फलं तत् इति निश्चेतव्यम्। यदि स्वर्गादिफलं तर्हि नानुष्ठेयम्, परन्तु स्वर्गादिफलार्थं न, अपि तु विद्याकार्याय एव। विद्यायाः कार्यं तु मोक्षः, फलप्राप्तिः, परमपुरुष साक्षात्कारः, तदर्थमेव भवति, विद्याकार्याय एव भवति। नाम इदं नित्यनैमित्तिकप्रायश्चित्तादिकमपि यस्मिन् आश्रमे यस्मिन् वर्णे च विद्यमानेन अनुष्ठेयम् इत्येवं रूपेण विहितं वर्तते, तदाश्रमे विद्यमानेन तत् वर्णे विद्यमानेन अनुष्ठेयमेव। अनुष्ठितस्य फलं तु तत्र प्रोक्तं स्वर्गादिकं न भवति, प्रत्युत विद्यायाः योऽयं कार्यः मोक्षरूपः वर्तते तदर्थमेव भवति। विद्याकार्याय एव हि विदुषः अग्निहोत्राद्यनुष्ठानम्। विद्यायाः कार्यं तु मोक्षः, विद्यायाः कार्यं तु भगवत्साक्षात्कारः, तदर्थम् अग्निहोत्रादिकम् अनुष्ठेयम्। नाम अग्निहोत्रादिकार्यादिषु अपि सर्वत्रापि परमपुरुषस्य अनुसन्धानमेव कुर्वन् अनुतिष्ठेत् इत्यर्थः। अतः अग्निहोत्राद्यनुष्ठानं विदुषः विदुषः विद्वत्कार्यार्थत्वात् इति उपपादयति। एतत् कथमवगम्यते? तत्र प्रमाणं किं? दर्शनात्।
दर्शनात् चेत् श्रुतेः इत्यर्थः, श्रुतिदर्शनात् इत्यर्थः। किं श्रुतिः वक्ति? अग्निहोत्रादिकम् अनुष्ठेयमेव इति वक्ति। किं तमेतं वेद अनुवचनेन ब्राह्मणा विविदिषन्ति। ब्राह्मणाः एतं परं ब्रह्मतत्त्वं साक्षात्कार्यमाणं परमपुरुषतत्त्वं एवमेव वेत्तुम् इच्छन्ति, विविदिषन्ति। कथं वेत्तुम् इच्छन्ति? यज्ञेन, दानेन, तदपि कथम्? अनाशकेन यज्ञेन, त्यक्तेन यज्ञेन न, अनाशकेन नष्टेन यज्ञेन, त्यक्तेन यज्ञेन। अग्निहोत्रादिकं परित्यजति चेत् न ज्ञातुं प्रभवति। अनाशकेन निरन्तरमनुष्ठीयमानेन स्वाश्रमानुगुणं स्ववर्णानुवर्णानुगुणं च नित्यनैमित्तिकादिकं निखिलमपि अनुष्ठीयमानेनैव यज्ञेन एव, अनुष्ठीयमानेन यज्ञेन एव, अननुष्ठीयमानेन न भवति। अतः यज्ञेन, दानेन, तपसा अपि, अनाशकेन तपसा, अनाशकेन यज्ञेन, अनाशकेन दानेन इत्यर्थः। यज्ञेन, दानेन, तपसा, नाशकेन इत्यादिना अग्निहोत्रादीनां विद्यासाधनत्वम्। अतः अग्निहोत्रादिकमपि निखिलमपि विद्यायाः एव साधनं भवति, परमपुरुषप्राप्तौ एव साधनं भवति इत्यादिना अग्निहोत्रादीनां विद्यासाधनत्वं। विद्यायाश्च आप्रयाणात् अभ्यास आधेय अतिशयाः आहरहरुत्पाद्यत्वात्। विद्या तु कियत्पर्यन्तम्? आप्रयाणात् इति पूर्वमेव प्रोक्तम्। शरीरवियोगपर्यन्तमपि विद्या अनुष्ठीयते, तावत्पर्यन्तमपि अनुष्ठीयमाना एषा विद्या एतस्मिन् आधेये। विद्या कुत्र अनुष्ठीयते? अत्र अनुष्ठीयते। नाम परमपुरुषस्य अनुसन्धानं सततं क्रियते, भक्त्या क्रियते, ध्यानेन क्रियते। सततं परमपुरुषस्य अनुसन्धानं करोति चेत् कुत्र करोति? आत्मनि करोति। तर्हि आत्मा आधेयः अभूत्, आधारः परमात्मा अभूत्। परमात्मा अधिकरणक, जीवात्मा आधेयक अनुसन्धानमिदम्, सततम् अनुसन्धानं। तर्हि तदाधेय अतिशयः जायते एव खलु। यथा मन्दिरादिषु परमपुरुषस्य दिव्यमङ्गलविग्रहस्य आराधनादिकं भवति, अतः मन्दिरस्य तु आधेयस्य एकः अतिशयविशेषः वर्तते। योऽयम् अतिशयविशेषः कुत्रापि बहिः तस्मात् मन्दिरात् अन्यत्र न लभ्यते। अतः यत्र परमपुरुषस्य अनुसन्धानं भवति तत्र तु आधेये अतिशयविशेषः, तत्र तु आधेये कश्चन माहात्म्यविशेषः भवत्येव, महत्ता भवत्येव। एवम् आत्मनि एव अनुसन्धानं सततं भवति, अहरहः सर्वदा करोति। अतः सर्वदा करोति, सर्वदा अहरहः अपि एतस्मिन् आत्मनि आधेय अतिशयः भवति। नित्यपूजां करोति, नित्य आराधनं करोति, नित्यं सन्ध्यावन्दनं करोति, नित्यं यज्ञादिकमनुतिष्ठति। अतः नित्यमेव अहरहः प्रत्यहम् आधेये अतिशयः जायते। यदि नित्यम् अनुष्ठानं न करोति तर्हि आधेये अतिशयः अपगच्छति। कदाचित् सतत अनुसन्धानार्थमपि सदवकाशः न भवति, अतः अनुष्ठानमपि परित्यजति। अतः ब्रह्मवित् ब्रह्म अनुसन्धानशीलः एव न भवति। अतः
ब्रह्मवित् ब्रह्मसाक्षात्कारयोग्यः परमपुरुषस्य सततम् अनुसन्धानं कुर्वाणः भक्तः तथापि तेन तु नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि यद्यद् विहितं तत्सर्वमपि अनुष्ठेयमेव येन अनुष्ठितेन आधेये आत्मनि अतिशयविशेषः अपि सततम् उपजायमानः भवति। आश्रम अतः आहाराहारोत्पाद्यत्वात् तदुत्पत्त्यर्थम् आश्रमकर्म आहारः अनुष्ठीयमेव। किम उत्पत्त्यर्थम्? आधेय अतिशय उत्पत्त्यर्थम्। आधेये अतिशयविशेषो भवेत् खलु, नाम आत्मनि अतिशयविशेषः भवेत्। अतः सर्वदा सार्वकालिकरूपेण यद्यत् कर्मादिकं विहितं तत्सर्वमपि अनुष्ठेयमेव। तदनुष्ठितम् अनुष्ठानं न हि फलान्तरं स्वर्गादिकम् अवापयति प्रत्युत मोक्षमेव अवापयति। अतः मोक्षार्थं परमपुरुषप्रीत्यर्थं परमपुरुषप्राप्त्यर्थम् एव इदं निखिलमपि अनुतिष्ठति। अतः उद्देशः मोक्षः, न तु उद्देशः स्वर्गः। उद्देशः यदि स्वर्गादिकं भवति तदानीं मोक्षार्थं विद्यमाने एतस्मिन् ब्रह्मविदि आधेय अतिशय विशेषः न जायते। मोक्षार्थं तु करोति, स्वर्गाद्यर्थं तु न, इंद्रादिलोकावाप्त्यर्थं तु न। अतः आधेय अतिशय विशेषः जायते। इसलिए बोलते हैं गृहस्थों जो कर्म करते हैं, मुमुक्षुओं जो कर्म करते हैं, उन दोनों में फर्क है। क्योंकि गृहस्थों लौकिक फल के निरीक्षा के साथ करते हैं, मुमुक्षुओं तत्फल निरीक्षां ईषदपि न कुर्वन्ति, तत्फल उद्देशः एव न भवति। अत्र ब्रह्मवित् इति चेत् मुमुक्षुः एव। मुमुक्षुः एषः परमपुरुषस्य सतत अनुसन्धाने विद्यमानः। सः ध्यानं भगवदुपासनं करोति, तस्य अङ्गत्वेन रूपेण इव स्वकीयम् आश्रमोचितं वर्णोचितं च कर्मादिकम् अनुतिष्ठति। तदनुष्ठानेन आधेय अतिशय विशेषः एव जायते। आत्मनि तत्तादृशः माहात्म्यविशेषः महत्ताविशेषः स उपजायते। यादृशमहत्ताविशेषेण परमपुरुषं क्षणमपि विस्मर्तुं न शक्नोत्येव। अतः विद्योत्पत्तिः अस्ति खलु, तदर्थमेव भवति। यदि अहं तु ब्रह्मविद् अस्मि, अतः आश्रमकर्म मास्तु, वर्णोचितं कर्म मास्तु, अतः अग्निहोत्रादिकं मास्तु इति परित्यजति, तर्हि अनुष्ठानस्य अभावात् अन्तःकरणमपि क्रमेण दूषितं भवति। दूषितान्तःकरणस्य कृते तु ब्रह्मविद्या उत्पत्तिरेव न भवति। उत्पन्नविद्यः अपि कदाचित् उत्पत्त्यभावावस्थां प्राप्नोति। अतः दूषितान्तःकरणः न भवेत्। अतः नित्यनैमित्तिकप्रायश्चित्तादिकं च निखिलं कर्म वर्णोचितम् आश्रमोचितं च दायित्वानुगुणं च प्राप्तं निखिलमपि अनुष्ठेयमेव, परन्तु फलाभिसन्धिरहितम् अनुष्ठेयम्। परमपुरुष अभिसन्ध्या एव तत्प्राप्त्यर्थमेव तत्प्रीत्यर्थमेव तन्मुखोल्लासार्थमेव तत्सेवारूपमेव अनुष्ठेयम्, तत्सेवारूपमेव अनुतिष्ठति। अतः परमपुरुष उपासके अस्मिन् ब्रह्मविदि आत्मनि आधेय अतिशय विशेषः जायते। सः आधेयातिशयः आहरः उत्पद्यते। कियत्पर्यन्तं? यावता शरीरपरित्यागः न भवति तावत्पर्यन्तम् अनुतिष्ठति।
तावत्पर्यन्तमपि आत्मनि आधेय अतिशय विशेषः जायते। नाम परिपक्वतां प्राप्नोति इत्यर्थः। स्वतः परिपक्वः एव, अतः परमपुरुषस्य अनुसन्धानं सम्भवति। तत् परिपक्वदशातः न अवतरति कदापि। अतः इदं निखिलमपि अनुष्ठेयम्। न अग्निहोत्रादिकं तु केवलं विद्योत्पत्त्यर्थमेव खलु। विद्या उत्पन्ना, अतः परित्यक्तुं शक्यते। मुमुक्षु प्राप्ति अवस्था प्राप्त्यर्थं मुमुक्षुः अभवत्, ब्रह्मज्ञानी अभवत्, मोक्षः निश्चितः, अतः सततम् अनुसन्धानं करोति। अतः आश्रमवर्ण उचितं वर्णोचितं कर्म, दायित्वानुगुणं कर्म सर्वं परित्यक्तुं शक्नोति। मैं तो अभी ब्रह्मविद हो गया हूँ, अभी तो जरूरत नहीं है, त्रिदंड ग्रहण कर लिया हूँ मैं, इसलिए जरूरत नहीं है, इसे छोड़ देंगे तो क्यों? छोड़ना ही चाहिए ना। विद्या तो उत्पन्न। अग्निहोत्रादि साधुकृत्याः विद्योत्पत्त्यर्थाः विद्योत्पत्तेः प्राचीनं सुकृतं तत् प्राचीनं सुकृतं तो यावत् सम्पातमुषित्वा प्राप्यान्तं कर्मणः अनुभवेन विनष्टं भुक्तशिष्टं च प्रारब्धम्। ब्रह्मवित् अभूत् चेत् प्रारब्धकर्मादिकं भुक्तम् अवशिष्टं किमस्ति तत् साधुकृत्याः सुहृदः स्वीकुर्वन्ति। दुष्कृतं किमपि अवशिष्टं चेत् तत्सर्वं द्वेषिणः स्वीकुर्वन्ति। अस्मद्द्वेषिणः तत्र गच्छति। अतः शिष्टमेव नास्ति खलु, अतः किमर्थं कर्तव्यम्? सुहृदः साधुकृत्याः इत्यस्ति खलु, ते स्वीकुर्वन्ति इत्युक्तं खलु। यत्किमपि सुकृतं वर्तते तत्सर्वमपि ते स्वीकुर्वन्ति। तर्हि यदि एतस्य आधेय अतिशयविशेषस्य कृते एव एते सुकृतानि भवन्ति, सुष्ठुकृतानि कार्याणि अग्निहोत्रादीनि भवन्ति, तर्हि ते अस्माकं शरीरवियोगकाले स्वीकुर्वन्ति इति उच्यते खलु। तत् किं स्वीकुर्वन्ति? तर्हि किमपि अस्त्येव न। अतः तस्य कः विषयः? साधुकृत्यः स्वीकुर्वन्ति खलु सुकृतं, तत्कृते विषयः कः? यतोहि एतस्य आधेय अतिशयविशेषस्य आधेय अतिशयोत्पत्त्यर्थमेव एतत् कर्मादिकं भवति चेत्, यदि ब्रह्मविद् भवति, मुमुक्षुः भवति, अनन्तरमपि एतत् वर्णोचितम् आश्रमोचितं कर्म अनुतिष्ठति, तस्मात् प्राप्तं फलं कः स्वीकरोति इति चेत् साधुकृत्यः स्वीकुर्वन्ति, मित्राणि स्वीकुर्वन्ति साधुकृत्यः। यदि इदानीम् आधेय अतिशयस्य कृते एव एतदपि भवति इत्युच्यते, तर्हि तेषां कृते किमपि न भवति खलु। सुहृत् कृते, मित्रस्य कृते, सुहृत् मित्रम् इति चेत् तदेव। सः सर्वं स्वमित्राय अर्पयितुं समर्थः, सः यच्छति स्वकीयं निखिलमपि तत्कृते तर्पयति। तर्हि इदानीम् एतस्य कृते किमपि अस्त्येव न, सर्वं तु स्व आधेय अतिशयस्य कृते एव भवति। तर्हि एतस्य कः विषयः इति कदाचित् सन्देहः भवेत्। तदर्थं वक्ति अतोऽन्यापि ह्येकेषाम् उभयोः, अतः अन्याः अपि विद्याधिगमात् पूर्वोत्तरयोरुभयोरपि पुण्यकर्मणोः प्रबलकर्म प्रतिबद्धफलाः साधुकृत्याः
अनन्ताः सम्भवन्त्येव तद्यत् सम्भवति तदर्थमेव इदमुच्यते साधुकृत्याः स्वीकुर्वन्ति। अग्निहोत्रादिकम् अनुतिष्ठति। अग्निहोत्रादिकं यद्वर्तते तत् किमर्थमिति चेत् ब्रह्मविद् अतः विद्योत्पत्त्यर्थः एव, न तु स्वर्गादिप्राप्त्यर्थः। यतोहि फलाभिसन्धिरहितं करोति। किमपि लौकिकं फलादिकम् अनुसन्धाय नानुतिष्ठति मुमुक्षुः। ब्रह्मप्राप्त्यर्थमेव परमपुरुषसाक्षात्कारार्थमेव अनुतिष्ठति। अतः इमानि कर्माणि अपि निखिलानि तदर्थमेव भवन्ति। आधेय अतिशय उत्पत्तिपूर्वकाः भवन्ति। अतः विद्योत्पत्त्यार्थाः एव। विद्योत्पत्त्यर्थाः ये वर्तन्ते ततः अन्या अपि याः वर्तन्ते विद्याधिगमात् पूर्वोत्तरयोः उभयोः अपि पुण्यकर्मणोः अन्याः अपि साधुकृत्याः वर्तन्ते खलु। तत्कृते एव अयं विषयः। को विषयः? साधुकृत्याः स्वीकुर्वन्ति सुहृदः साधुकृत्याः इत्यस्य विषयः। अथवा वदति पुण्यकर्मणोः कयोः? प्रबलकर्मप्रतिबद्धफलाः साधुकृत्याः। अनेन इतोपि अधिकादधिकं सर्वम् अनुष्ठितं प्रबलं कर्मादिकं तत्सर्वमपि फलं यच्छन्त्येव, परन्तु इदानीम् एतस्य कृते न यच्छन्ति। किमर्थमिति चेत् एषः मोक्षाभिलाषी। अतः एतत् सर्वम् अनुष्ठानं तु कृतं, तत् कुत्र गच्छति? यदि तत्सर्वं ये परं मित्राणि वर्तन्ते तेषां कृते भवति। इसलिए तो अच्छे लोगों का मित्र करने में बहुत लोग जुड़ते रहते हैं और उनके साथ रहते हैं। उन्होंने अच्छा कुछ किया तो हमें भी कुछ मिल जाएगा। अंत में कभी भी तो हमें याद करते हैं। इसलिए उन्होंने कुछ छोड़ के गया तो हमें मिलेगा। अच्छा मिलना चाहिए, इसलिए मित्र रूप में रहेंगे। हम अच्छे नहीं रहेंगे तो हम बुरे रहेंगे तो उनका बुरा सब हमारे पास आ जाएगा। क्योंकि द्वेषिणः दुष्कृतः साधु दुष्कृतः दुष्कृत्यः सुहृदः साधुकृत्यां द्वेषिणः अरयः दुष्कृतं यद्वर्तते तत्सर्वं स्वीकुर्वन्ति। अतः प्रबलकर्मप्रतिबद्धफलाः ये वर्तन्ते, प्रबलकर्माणि तानि सर्वाण्यपि कर्माणि प्रतिबद्धफलानि, फलं दातुं सिद्धं, परन्तु इदानीम् एतस्य मुमुक्षुफलमेव वर्तते। अतः मोक्षमेव फलम् इत्येवं रूपेण वर्तते एषः मुमुक्षुः। अतः सर्वं प्रतिबद्धं, तत्सर्वं प्रतिबद्धफलं कर्मादिकं यद्वर्तते सुकृतादिकं तत्सर्वं मित्राणि स्वीकुर्वन्ति। सुहृदः तत्कृते भवति। अतः मोक्षार्थं विद्यमानाः ये वर्तन्ते तद्विहाय अन्येपि बहवः असङ्ख्याः अनेकाः एतस्य समीपे वर्तन्ते। तत्कृते एव एतदुक्तं सुहृदः साधुकृत्याः दुष्कृतः इत्यादिरूपेण। तद्विषयमिदं येकेषां शाखिनां वचनं तत्र तस्य पुत्राः दायमुपयान्ति सुहृदः साधुकृत्याम् इत्यादि। तस्य पुत्राः दायमुपयान्ति, पुत्राणां कृते दायरूपेण भवति। दायादिः, यः दायं स्वीकरोति सः दायादिः, भागं स्वीकरोति इत्यर्थः।
उनका पुण्य कर्मों का भी भागीदार ये बन जाएंगे, भाग लेने वाले, दाई लेने वाले, दायाद। के दायम स्वीकुर्वन्ति चेत, वो अपने आप बांट नहीं सकते। जो अच्छे हैं उनके लिए सुकृतः आयात, ये उसी पुत्रों में दुष्ट है, अरि है, शत्रु रूप में है, उनके लिए उनका कोई दुष्कृत है तो उसका फल वहां आ जाए। विद्यया तस्य पुत्रादायमुपयन्ति सुहृदः साधुकृत्यामिति विद्यया अश्लेष विनाश श्रुतिश्च तद्विषया। विद्यया अश्लेष विनाशो भवतः इत्युक्तं खलु। एषः ब्रह्मवित् सः अनुतिष्ठति, तत्कृते पुण्यं भवति, परन्तु पुण्यं न श्लिष्यते। यत् पूर्वं किमपि पुण्यं कृतं तत् सर्वं नष्टं भवति, विनाशो भवति। विनाशो भूत्वा कुत्र गच्छति? ये परं मित्रारयः वर्तन्ते तेषां सविधे गच्छति, अरीणां सविधे दुष्कृतं गच्छति, यद् मित्राणां सविधे सुकृतं गच्छति, नाम सुकृतफलम् इत्यर्थः। अतः विद्यया अश्लेष विनाश श्रुतिश्च तद्विषया, या अवशिष्टा वर्तते खलु एतेषां कृतकर्मणः फलरूपेण, तद्विषय एव, तद्विषया एव। अतः अश्लेष विनाशौ कुत्र गच्छतः? अश्लिष्टाः सुकृत दुष्कृत रूपेण विद्यमानाः, विनष्टाः सुकृत दुष्कृत रूपेण विद्यमानाः कुत्र गच्छन्ति इति चेत् मित्राणां सविधे हरीणां सविधे च गच्छति। यदेव विद्यया इति अनुष्ठितस्यापि कर्मणः फलप्रतिबन्धसम्भवं पूर्वोक्तं स्मारयति। कर्म अनुष्ठितं, परन्तु तस्य फलस्य प्रतिबन्धो भवति, यतोहि एषः ब्रह्मवित्। कृतं कर्म अग्निहोत्रं, तस्य फलं तु स्वर्गः, परन्तु स्वर्गः प्रतिबद्धो भवति। प्रत्युत एतस्य आत्मनः मोक्षार्थम् अपेक्षित आदरातिशय विशेषः कश्चन समुपजायते, अतिशय विशेषः जायते आत्मनि, आधेयातिशय विशेषः। अनुष्ठितं खलु, तस्य तु फलं तु नाभूत्। तत् कः स्वीकरोति इति चेत् सुहृदः। कर्मणां फलप्रतिबन्धसम्भवं पूर्वोक्तं स्मारयति। यदेव विद्ययेति, यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति। विद्यया ब्रह्मविद्यया ब्रह्मविद्याम् अपेक्ष्य तदर्थम् आराधनरूपम् अनुसन्धानरूपं सद्विद्यारूपं भगवत् ब्रह्मविद्यारूपेण यदनुतिष्ठति तदेव वीर्यवत्तरं भवति। क्रियमाणं कर्म सर्वमपि अनुष्ठेयमेव, ब्रह्मविद्यायाः अङ्गत्वेन रूपेण अनुष्ठेयम्, अतः तत् वीर्यवत्तरं भवति इति उद्गीतविद्यायाः क्रतुफल अप्रतिबन्धफलत्ववचनेन। उद्गीतविद्या कर्माङ्गविद्या सा विद्या एव, विद्या ब्रह्मविद्या सा। ब्रह्मविद्यारूप उद्गीतविद्यायाः अनुष्ठानेन कर्माङ्गत्वात् कर्मणि अपि आदेयातिशयविशेषः भवति, अतः तत् कर्म वीर्यवत्तरं भवति।
ब्रह्म अतएव खलु मुमुक्षु भक्तः आपने किया हुआ तो कर्म अत्यंत प्रबल ही होगा, इसलिए आपसे ही मुझे करवाना है इत्यादि वदंती खलु। इसलिए आप संकल्प करो, पीछे पड़ जाते हैं, उसको करना पड़ता है। भक्त पराधीनः अतः अनुतिष्ठति परंतु फलाभिसंध्या न करोति। अथवा फलाभिसंध्या न करोति परंतु विद्यायाः अंगरूपेण क्रियमाणं तत् अतः अत्यन्तं प्रबलम्। कथमित्यस्य कृते एतद् उदाहरणरूपेण दर्शयति। उद्गीतविद्या तु ब्रह्मविद्यायाः अंगरूपेण विद्या कर्माङ्गविद्या। अतः कर्मांग ब्रह्मविद्यायाः सम्बन्धेन तत् कर्म अंगिरूपं कर्म आधेय अतिशयं प्राप्नोति, अतिशायितं भवति। अतः क्रतुफल अप्रतिबन्धफलत्ववचनेन अनुष्ठितस्यापि कर्मणः फलप्रतिबन्धः सूच्यते। तदानीमपि तत्कर्म फलं न प्रापयति। कुतः? एषः मुमुक्षुः, एषः अनुष्ठाता। अतः विदुषः अनुष्ठितप्रतिबद्धफलविषयं सुहृदः साधुकृत्यामिति। विदुषः अनुष्ठितं तत् फलं न प्रापयति। अतः प्रतिबद्धफलं तत् अनुष्ठितं कर्म, प्रतिबद्धफलं यद्वर्तते तद्विषयमेव इदं साधुकृत्य विदुषः साधुकृत्याम् इत्यादि वचनम्। अतः किं विषयं तत् इति प्रश्नं कृतमासीत् खलु, तदर्थम् उत्तरं दत्त्वा अत्र उपसंहारं करोति। विद्वान् एषः ब्रह्मवित् परन्तु अनुतिष्ठति तत्कृते फलं प्रतिबद्धं भवति। यतोहि फलं तत्कृते यद्वर्तते अग्निहोत्राद्यर्थं स्वर्गादिकं तत्प्राप्तं भवति चेत् एषः ब्रह्मविद् स्वर्गं गच्छति, तत्तु सः नेच्छत्यपि। अतः तत्कृते स्वर्गप्राप्तिर्न भवति। परन्तु आत्मनः आधेय अतिशयविशेषस्तु जायते एव। परन्तु इदं प्रतिबद्धफलं यद्वर्तते कर्म तत्कर्म सुहृदः स्वीकुर्वन्ति। मित्राणि ये परं मित्राणि एतत् स्तरं मुमुक्षवः न अभवन्, ब्रह्मविद्याधिकारिणः न अभवन्, लौकिक पारलौकिक स्वर्गादि फल इच्छवः वर्तन्ते, तत्तादृशानां कृते इदं भवति। इसलिए बोलते हैं हमारा कुछ भी नहीं है, हमारा तो उन गुरु का संबंध से, उन दादा गुरु का संबंध से ये सब प्राप्त हो रहा है। ये कैसा भाई लौकिक फल, वो तो ब्रह्मविद है, तो उन्होंने बहुत किया ना, उसका तो उनको कुछ उपयोग तो है ही नहीं। परंतु शरीर वियोग पर्यंत तो तेन अनुष्ठेयमेव आसीत्। अतः अनुष्ठितस्य यत् वस्तुस्थितिरूपं फलं वर्तते तत् फलं वयम् इदानीं भुञ्जामहे। यतोहि वयं तस्य सुहृदः, तस्य मित्राणि, तत्सम्बन्धिनः। we were in his good book, इसलिए हमें मिलता है, ऐसा बोलते हैं लोग। अतः सुहृदः साधुकृत्यां मिथ्याकारकं प्रतिबद्ध कर्म विषयं फल विषयमेव तत् इति शाठ्यायनिकं वचनं। शाठ्यायन शाखिनां एतेषां वचनम् इति तदाधारेण अस्य निर्णयः इत्येवं रूपेण उपपादयति इति। अग्निहोत्राद्यधिकरणम्
अग्निहोत्रादिदुदत्कार्यायैव तद्दर्शनात् अतोऽन्याभिः अतोऽन्याभिह्येकेषामुभयोः यदेव विद्ययेति हि इति सूत्रत्रयात्मकम् इदम् अधिकरणं सम्पूर्णं। श्रीमते रामानुजाय नमः। अथ अग्रे आवर्तिपादस्य अन्तिमम् अधिकरणं तत् इतरक्षपणाधिकरणं। तदग्रे पश्यामः।